तो सांख्य दर्शन चक्षीख्याय धातुना सांख्य शब्दस्य निष्पत्तिः संजायते। तत्र प्रकरणग्रन्थरूपेण ईश्वरकृष्णविरचिता सांख्यकारिका वर्तते। सांख्यकारिकायां तत्र प्रथमकारिका दुःखत्रय अभिघाता जिज्ञासा तद अभिघातके हेतौ दृष्टे सा पार्था चेन्नैकान्तात्यन्ततो अभावात्। अन्वयः दुःखत्रय अभिघातात् तद अभिघातके हेतौ जिज्ञासा दृष्टे सा अपार्था चेत न एकांता अत्यंततो अभावात्। अर्थात हिंदी अर्थ, तीन प्रकार के दुखों से प्राणी प्रतिदिन पीड़ित रहते हैं और उस दुख के अभिघात विनाश के कारण को जानने की इच्छा करनी चाहिए। लौकिक अथवा दृष्ट उपायों से उस जिज्ञासा की पूर्ति हो जाएगी, अर्थात लौकिक उपायों से जो तीन प्रकार के दुख हैं उनका नाश हो जाएगा, ऐसा नहीं है। लौकिक उपायों से निश्चित रूप से और सदा के लिए दुखों का अभाव नहीं होता। अर्थात कि लोक में जैसे शिरोवेदना या अन्य किसी तरह का शारीरिक मानसिक कष्ट है और लौकिक तंत्र औषधि मणि आदि के द्वारा हम चाहें कि सदा सदा के लिए उसका निवारण हो जाए, तो ये संभव नहीं है। तो सदा सदा के लिए निवारण कैसे होगा इन तीन दुखों का? क्योंकि किसी के सिर में आज वेदना है, कोई वो मेडिसिन दवाई औषधि का उपयोग कर लेता है और अनंतर फिर दूसरे दिन तीसरे दिन व्याधि हो जाती है, फिर से वेदना हो जाती है। तो इस व्याधि का अत्यंताभाव तो हुआ नहीं, एकांतिक लाभ तो हुआ लेकिन अत्यंताभाव नहीं। फिर पुनः पुनः इस तरह के बहुत सारे दुख हैं। यद्यपि न्याय आदि में 21 प्रकार के दुखों का वर्णन है, परंतु सांख्य दर्शन में सभी प्रकार के दुखों का अंतर्भाव तीन प्रकार के दुखों में ही कर दिया गया है। तो ये जो तीन प्रकार के दुख हैं, तो लौकिक उपायों से इनका निवारण हो जाएगा, ऐसा नहीं है। लौकिक उपायों से निश्चित रूप से सदा सदा के लिए दुखों का अभाव नहीं होता। तो संस्कृत व्याख्या तदिदम आहु दुःखत्रय विघाता जिज्ञासेति। तत्र दुःखत्रयम् आध्यात्मिकम् आधिभौतिकम् आधिदैविकं चेति। तत्र आध्यात्मिकं द्विविधम्। त्रिविध दुःखानां मध्ये प्रथमम् आध्यात्मिकं, द्वितीयम् आधिभौतिकं, तृतीयम् आधिदैविकं। त्रिविध दुःखाः सन्ति। तत्र आध्यात्मिकं प्रथमम् अस्ति। आध्यात्मिकम् अपि द्विविधं भवति, शारीरं मानसं चेति। शारीरम् अवातपित्तश्लेष्म विपर्यय कृतं जरातिसारादि, मानसं प्रिय वियोग अप्रिय संयोगादि। शारीरिकं दुःखं वायुआदि विकाराणां पित्तादि विकारैः शरीरे श्लेष्म कफादिभिः ज्वर अतिसारे विभिन्न प्रकारस्य रोगाः सन्ति। तत्र एते तु शारीरिकं दुःखानि सन्ति। मानसं प्रिय वियोग अप्रिय संयोगादि, यद् भवन्तः इच्छन्ति तद् न मिलति, यद् अनिच्छन्ति तद् सहजं प्राप्नोति, तदेव मानसं दुःखम्। आधिभौतिकं चतुर्विध भूतग्रामम्। आधिभौतिकं दुःखम् अपि भवति, यथा मनुष्य पशु मृग पक्षी सरीसृप दंश मशक यूका मतकुण मत्स्य मकर ग्राहस्थावरेभ्यो जरायुज अंडज स्वेदज उद्भिजेभ्य सकाशाद उपजायते। अब मनुष्यों के द्वारा, मनुष्य ही पशु आदि द्वारा, मृग पक्षी आदि द्वारा, मशक आदि मतकुण आदि द्वारा, या जरायुज अंडज पिंडज इत्यादि सकाशात एतेषां सकाशादि यद् दुःखं भवति, यादृशं दुःखम् उपजायते तादृशं दुःखम् आधिभौतिकं भवति। अन्येषां प्राणी
प्राणिना यद् दुःखं भवति तदादि भौतिकं वक्तुं शक्यते। आधिदैविकं देवानामिदं दैवं देवैः प्राप्तं यद् दुःखं तदाधिदैविकं दिवः प्रभवतीति वा दैवं तदधिकृत्य यदुपजायते। यथैव शीत अत्यधिक शीत शीतलता यदा वर्तते, उष्णता यदा वर्तते, अत्यधिक वात वायुवेगः, वर्षा अतिवृष्ट्या, असनिपातादिकम्, अकाल इत्यादयः यदा सस्या न भवन्ति, वृष्टिर्न भवति, अकालः यां वदन्ति इत्यादयः दुःखा भूकंप भूत भूत भूमि कंपति तो इत्यादयः दुःखादि दैविकं देवप्रकोपात् भवन्ति। देवप्रकोपात् यानि दुःखानि भवन्ति तानि आदिदैविकं भवन्ति। एवं यथा दुःखत्रय विघाता जिज्ञासा कार्या विविध दुःखानां पुनः पौनेन अविघातेन स्वाभाविकी जिज्ञासा उत्पद्यते कथम एतेषां निराकरणं भवेत्। तदविघातके हेतौ तस्य दुःखत्रयस्य अविघातको यो असौ हेतुः तत्रेति दृष्टे सापार्था चेत् दृष्टे हेतु दुःखत्रय विघातके सा जिज्ञासा अपार्था चेत् यदि तत्र आध्यात्मिकस्य द्विविधस्यापि आयुर्वेदशास्त्र क्रियया प्रियसमागम अप्रियपरिहार कटु तिक्त कषाय क्वाथादिभिर्दृष्ट एव आध्यात्मिकोपायः से रक्षादिना अभिघाते न एकांतात्यंतो भावात् इत्यादि इत्यादि त्रिविध दुःखानां यद्यपि वयम् उपायाः कुर्मः परञ्च उपायैः अपि सर्वदा सर्वदा कृते दुःखानां निवारणं न भवति। न एकांतात्यंतो भावात् यदि एकान्ततः अवश्यम् एकान्तिक लाभः तु भवति अत्यन्ततः, परञ्च अत्यन्ततः नित्यलाभः न भवति। दृष्टेन हेतुना अभिघातो न भवति। लौकिक उपायैः एतेषां दुःखानां निराकरणं निवारणं न भवितुं शक्नोति। लौकिक उपाये एकान्तिकं लाभं भवति, परञ्च आत्यन्तिकं सर्वदा कृते सर्वथा प्रत्येकजन्मनि अभावो भवेत् दुःखानाम् एवं न भवितुं शक्नोति। यदा कदा दुःखानि भवन्ति एव, शीत उष्ण देवप्रकोपात् आदि भौतिक दुःखानि, आध्यात्मिक दुःखानि, शारीरिकं मानसिकं, प्रियवियोग अप्रियमेलनम् इत्यादयः। तस्मात् अन्यत्र एकान्तात्यन्ताविघातके हेतु जिज्ञासा विविदिशा कार्यते। अतः कथम् एतेषां त्रिविध दुःखानाम् अत्यन्ताभावो भवेत् एतदम् अधिकृत्य कथम् एतेषां विघात भवेत् एतेषां जिज्ञासा कर्तव्यं करणीयम्। जिज्ञासया कथम त्रिविध दुःखानां सदा सर्वदा एतेषां दुःखानां निवारणं भवेत् सर्वदा कृते येन मानवः सदैव सुखिनः स्यात्। एतादृशः किम् अस्ति वयं पठामः यद् लौकिक उपायैः तु त्रिविध दुःखानाम् अत्यन्ताभावो न भवति। एकान्तिक लाभः तु भवति परञ्च अत्यन्ताभावः न भवितुं शक्नोति। तो वयम् अग्रे द्वितीयकारिकायां वयं पठामः यत् ये आनुषविकाः उपायाः सन्ति। प्रथमं तु दृष्टोपायाः वयं पठिताः, परञ्च इदानीम् आनुषविका उपाये अपि अत्यन्ताभावो न भवति। आनुषविक उपाय वेदादि अनुष्ठानादि मणिमन्त्र औषधि इत्यादि यद्धार्मिक उपायैः पाठ पूजा इत्यादयः विभिन्न धर्मेषु ये उपायाः कुर्वन्ति जनाः तादृश उपायाः अनुषविकाः उपायाः वेदादि उपायाः वेदादिषु ये उपायाः मंत्र जप पाठ इत्यादयः सन्ति ते सर्वे आनुषविकान्तर्गतं भवन्ति। तो एतैः
अनुषविकोपाये अपि अत्यन्ताभावो न भवति दुःखम् एकान्तिकलाभो भवितुं शक्नोति परञ्च अत्यन्ताभावो न भवति यथा कस्य कस्य गृहे कश्चित् दम्पतिः अस्ति तस्य गृहे सन्तान नास्ति सन्तानप्राप्त्यर्थं ते सन्तानगोपालपाठ इति लोके सिद्धं वर्तते ते कारयन्ति परञ्च सन्तानोत्पत्ति न भवति पुनः कारयन्ति महती दक्षिणां दत्त्वा पुनः अपि न भवति पुनः कारयन्ति यदा भवति एव अनन्तरम् अनुष्ठानानन्तरं तु तत्र कश्चित् दोषेण मन्त्रजपादिदोषे अथवा सन्तानं भवति एव न जीवति अथवा जीवति तो 10 वर्षपर्यन्तं 20 वर्षपर्यन्तं 25 30 वर्षपर्यन्तं पुनः दुःख तो इत्यत्र स्वाभाविकी शंका चिंता मनसि स्वाभाविकी जिज्ञासा उत्पद्यते यत् आनुषविकोपायैः अपि दुःखानां सदा सर्वदा कृते निवारणं न भवितुं शक्नोति तो एतेषां निराकरणं कथं भवेत् न लौकिकोपाये न आनुषविकोपाये सदा सर्वदा कृते एतेषां दुःखानां अत्यन्ताभावो न दृश्यते एकान्तिकलाभः भवति कश्चित् क्षणं सन्तानोत्पत्ति भवितुं शक्नोति परञ्च यदा स वयसीं गता तदा स दुष्टः लम्पटः भवति तस्य स अपि दुःखं ददाति तु तादृशः सन्तानः किमर्थं दम्पतिः इच्छति तो दुःखा तो भवन्ति तथैव रोगादयः सन्ति इदानीं रोगशान्तिर्भवति पुनः पञ्चवर्षानन्तरं पुनः रोगोत्पत्तिर्भवति तो सदा सर्वदा कृते रोगाणामपि विविधदुःखानाम् अत्यन्ताभावो भवति एकान्तिकलाभः भवितुं शक्नोति तत्र नास्ति चिन्ता परञ्च अत्यन्ताभावो न भवति अतः त्रिविधदुःखानाम् अत्यन्ताभावः कथं भवेत् तो अत्र शङ्का जायते तो अत्र द्वितीयकारिकायाम् उच्यते व्यक्त अव्यक्तज्ञ विद्यामा तो सांख्यकारिकायां व्यक्त अव्यक्त अज्ञ एतेषां त्रयाणां विज्ञानात् एतेषां ज्ञानात् एव त्रिविधदुःखानाम् अत्यन्ताभावः भवितुं शक्नोति तो ज्ञ व्यक्त अव्यक्त इति के सन्ति वयम् अग्रे पठामः तो इति प्रथमकारिकायाः विवेचनं संक्षिप्त सूक्ष्मरूपेण वर्णितम् इति शम्